नमस्काराः बन्धवः। सिद्धान्तकौमुद्याः वादिप्रकरणपाठे विगतपाठे त्रपूषलज्जायाम् इति पर्यन्तं धातूनां रूपाणि उक्तानि। ततः अग्रे कपि चलने इत्यारभ्य केषाञ्चित् धातूनां रूपाणि उच्यन्ते। कपि धातुः इदित् वर्तते। इदित्वात् नुमि नकारस्य अनुस्वारे परसवर्णे कंप इति धातुरूपं भवति। अस्य धातोः रूपाणि लटि कंपते, कंपेते, कंपन्ते, कंपसे, कंपेते, कंपत्वे, कंपे, कंपावहे, कंपामहे। लिटि चकंपे, चकंपाते, चकंपिरे, चकंपिषे, चकंपाथे, चकंपित्वे, चकंपे, चकंपिवहे, चकंपिमहे। लुटि कंपिता, कंपितारौ, कंपितारः, कंपितासे, कंपितासाथे, कंपितात्वे, कंपिताहे, कंपितास्वहे, कंपितास्महे। लिटि कंपिष्यते, कंपिष्येते, कंपिष्यन्ते, कंपिष्यसे, कंपिष्येते, कंपिष्यद्वे, कंपिष्ये, कंपिष्यावहे, कंपिष्यामहे। लोटि कंपतां, कंपेतां, कंपन्तां, कंपस्व, कंपेतां, कंपत्वं, कंपै, कंपावहै, कंपामहै। लङि अकंपत, अकंपेतां, अकंपन्त, अकंपथाः, अकंपेतां, अकंपत्वं, अकंपे, अकंपावहि, अकंपामहि। विधिलिंगि कंपेत, कंपेयातां, कंपेरन्, कंपेथाः, कंपेयातां, कंपेत्वं, कंपेय, कंपेवहि, कंपेमहि। आशीर्लिंगि कंपिशिष्ट, कंपिशीयास्तां, कंपिशीरन्, कंपिशीष्ठाः, कंपिशीयास्तां, कंपिशीत्वं, कंपिशीय, कंपिशीवहि, कंपिशीमहि। लुङि अकंपिष्ट, अकंपिशातां, अकंपिशत, अकंपिष्ठाः, अकंपिशाथां, अकंपित्वं, अकंपित्वं, अकंपिषि, अकंपिष्वहि, अकंपिष्महि। लृङि अकंपिष्यत, अकंपिष्येतां, अकंपिष्यन्त, अकंपिष्यथाः, अकंपिष्येतां, अकंपिष्यत्वं, अकंपिष्ये, अकंपिष्यावहि, अकंपिष्यामहि। अत्र ग्रन्थे कंपते, चकंपे इति एकं रूपं, लटि च एकं रूपम् उक्तमस्ति। अग्रे रबि, लबि, अबि शब्दे शब्दार्थकाः एते त्रयः धातवः सन्ति। शब्द शब्दे अर्थात् शब्दोच्चारणे त्रयोपि इदितः सन्ति। इदित्वात् नुमि रम्ब, अम्ब, लम्ब इति धातवो भवन्ति। तेषां रूपाणि रवि धातोः रम्बते, लिटि ररम्बे, लुटि रम्बिता, लिटि रम्बिष्यते, लोटि रम्बतां, लङि अरम्बत, विधिलिङि रम्बेत, आशीर्लिङि रम्बिशिष्ट, लुङि अरम्बिष्ट, लृङि अरम्बिष्यत। एवमेव लवि धातोः लटि लम्बते, लिटि ललम्बे, लुटि लम्बिता, लिटि लम्बिष्यते, लोटि लम्बतां, लङि अलम्बत, विधिलिङि लम्बेत, आशीर्लिङि लम्बिशिष्ट, लुङि अलम्बिष्ट, लृङि अलम्बिष्यत। अम्ब धातोः लटि अम्बते, लिटि आनम्बे। तस्मान्नुट् द्विहल इति सूत्रेण द्विहल्त्वात् धातोर्नुडागमो भवति। लुटि अम्बिता, लिटि अम्बिष्यते, लोटि अम्बतां, लङि आम्बत, विधिलिङि अम्बेत,
आशीर्लिंगी अम्बिशिष्ट लुंगी आम्बिष्ट लिंगी आम्बिष्यत। अम्बा शब्द अस्मादेव धातु जायते अम्ब धातु अप्रत्यये गुरुश्च हल इति सूत्रेण स्त्रीत्व विवक्षायां तापि अम्बा। अम्बा शब्द से एक अर्थ जाता है शब्द, अभी शब्दे वर्तते अतः अम्बते शब्द है, शब्दयति इति अम्बा शब्द। अतएव त्र्यंबका परमात्मा है। तीसरा अम्बा, अम्बा अर्थात शब्दा है। तीसरा अम्बा के सन्ति अकार उकार मकारश्च येषां योगे ओम इति भवति। तीसरा अम्बा अकार उकार मकाराः शब्दाः सन्ति अस्य स त्र्यंबकः। बहुव्रीहि समासे शेषाद् विभाषा इति वैकल्पिके कपि प्रत्यये समासान्ते त्र्यंबक शब्दः सिद्धः। व्याख्यान्तराणि बहूनि सन्ति। त्रीणि अम्बकानि यस्य अम्बकानि नेत्राणि स त्र्यंबकः त्रिनयनः भवतु। अग्रे लबि अवस्रंसने च लबि धातुः शब्दे अर्थेपि उक्तः अयम् अवस्रंसने अर्थेपि वर्तते। हिंदी भाषायां भवति खिसकना अवस्रंसनम् ऊर्ध्वात् अधः प्रति अवस्रंसनं भवति। तत्रापि वर्तते कः लम्ब धातुः। तत्र पद्ये न लम्बते दैष्टिकतां न निषीदति पौरुषे शब्दार्थौ सत्कविरिव द्वयं विद्वान् अपेक्षते। पूर्वमपि कदाचित् उक्तं षद् धातोः षद्लि विशरणगत्यवसाधनेषु इति धातोः निरूपण प्रसंगे सीदति इत्यत्र निषीदति निषीदति नि इति उपसर्गात् उपसर्गस्थात् निमित्तात् परस्य शोपदेशस्य सद धातोः सकारस्य सत्वं भवति। केन भवति सत्वं? सूत्रं स्मर्यते? न स्मर्यते। आदेश प्रत्ययो कथं भविष्यति? तस्य तु सात् पदाद्यो इति निषेधः अस्ति। पदादिरस्ति। उपसर्गात् शृणोति इति सूत्राग्रे किमपि सूत्रं वर्तते। सतिरप्रतेः प्रतिभिन्नात् उपसर्गात् उपसर्गस्तात् निमित्तात् परस्य सदेह सकारस्य मूर्धन्यादेशो भवति। प्रतिभिन्नः उपसर्गः अस्ति नि, तस्मात् परस्य सदेह मूर्धन्यं मूर्धन्यादेशो भवति। निषीदति एवं विषीदति। प्रसीदति इत्यत्र षत्वं न भवति यतोहि तत्र निमित्तं नास्ति। उपसर्गास्थात् निमित्तात् षत्वनिमित्तं किम्? एण एण्णन्तात् परस्य भवति। इति अकारान्तः उपसर्गः तत्र न भवति। प्रसीदति अत्र सकारः दन्त्यः, निषीदति विषीदति अत्र मूर्धन्यः। लम्ब धातोः तत्र प्रयोगः वर्तते न आलम्बति। आङ् पूर्वकस्य आङ् इति उपसर्गः तत्पूर्वकस्य प्रयोगः वर्तते आलम्बते। नालम्बते दैष्टिकतां केवलं भाग्यम् एव अवलम्ब्य न तिष्ठति। न निषीदति पौरुषे केवलं पौरुषमात्रेणैव कार्यमपि सिद्धं न भवति। द्वयोः आवश्यकता भवति। पौरुषस्यापि पुरुषार्थस्यापि भाग्यस्यापि। द्वयं विद्वान् अपेक्षते। द्वयं द्वयं किं? पुरुषार्थः एकः, भाग्यं द्वितीयः। द्वयम् अपेक्षितं भवति। अग्रे
कब्रि वर्णे वर्णे चित्रीकरणे रंगना हिंदी भाषायां भवति तत्र धातुः वर्तते ऋदित् कब धातुः अस्य रूपाणि लटि कबते लिटि चकबे लुटि कबिता लिटि कबिष्यते लोटि कबताम लंगि अकबत विधिलिंगि कबेत आशीर्लिंगि कबिशिष्ट लुंगि अकबिष्ट लिंगि अकबिष्यत क्लीब्रि अधार्ष्ट्ये धार्ष्ट्याभावे धृष्टतायाः अभावे अयं धातुः क्लीब धातुः क्लीब शब्द अस्मादेव धातोः साधनीयः लटि क्लीबते लिटि चिक्लीबे लुटि क्लीबिता लिटि क्लीबिष्यते लोटि क्लीबताम लंगि अक्लीबत विधिलिंगि क्लीबेत आशीर्लिंगि क्लीबिशिष्ट लुंगि अक्लीबिष्ट दृंगि अक्लीबिष्यत क्षिब्रि मदे गर्भे लटि क्षिबते लिटि चिक्षिबे लुटि क्षिबिता लिटि क्षिबिष्यते लोटि क्षिबताम लंगि अक्षिबत विधिलिंगि क्षिबेत आशीर्लिंगि क्षिबिशिष्ट लुंगि अक्षिबिष्ट लिंगि अक्षिबिष्यत क्षिब्रि कत्थने कत्थ प्रशंसायां श्लाघायां प्रशंसायां वर्तते अयं धातुः धातुः वर्तते शीभ लटि शीभते लिटि शिशीभे लुटि शीभिता लिटि शीभिष्यते लोटि शीभतां लंगि अशीभत विधिलिंगि शीभेत आशीर्लिंगि शीभिशिष्ट लुंगि अशीभिष्ट लिंगि अशीभिष्यत चिभ्रि च चिभ धातुः अपि श्लाघायाम् अर्थे वर्तते लटि चिभते लिटि चिचिभे लुटि चिभिता लिटि चिभिष्यते लोटि चिभतां लंगि अचिभत विधिलिंगि चिभेत आशीर्लिंगि चिभिशिष्ट लुंगि अचिभिष्ट लिंगि अचिभिष्यत रेभ्रि शब्दे रेव धातुः अस्ति शब्दे अर्थे लटि रेभते लिटि रिरेभे लुटि रेभिता लिटि रेभिष्यते लोटि रेभतां लंगि अरेभत विधिलिंगि रेभेत आशीर्लिंगि रेभिशिष्ट लुंगि अरेभिष्ट लिंगि अरेभिष्यत रिरेभे इति रूपम् अत्र लिखितमस्ति अभिरभि क्वचित् पठ्येते कस्मिंश्चित् ग्रन्थे इतः अग्रे द्वयोः अन्ययोः धातोः पाठो दृश्यते तौ धातुस्तः एकः अभिः अपरः रभिः द्वावपि इदितौ इदित्वात् नुमि अम्ब धातुः रम्भ धातुश्च भवति अम्ब धातुः लटि अम्भते लिटि आनम्भे लुटि अम्भिता लिटि अम्भिष्यते लोटि अम्भतां लङि अम्भत विधिलिंगि अम्भेत आशीर्लिंगि अम्भिशिष्ट लुङि आम्भिष्ट लिंगि आम्भिष्यत रम्भ धातुः लटि रम्भते लिटि ररम्भे लुटि रम्भिता लिटि रम्भिष्यते लोटि रम्भतां लङि अरम्भत विधिलिंगि रम्भेत आशीर्लिंगि रम्भिशिष्ट लुङि अरम्भिष्ट लिंगि अरम्भिष्यत कभी कभी प्रतिबंधे
प्रतिबंधे अर्थे स्तंभने अर्थे एतौ द्वौ धातु वर्तेते तत्र अष्टभि धातुः शोपदेशः अस्ति धात्वादे शः सः इति मूर्धन्यस्य दन्त्यः आदेशो भवति मूर्धन शकारे निवृत्ते तन्निमित्तकं ष्टुत्वम् अपि निवर्तते अतः टकारस्य स्थाने तकारो भवति इदित्वात् नुम् भवति अनुस्वारे परसवर्णे रूपं भवति स्तंभ स्तंभ धातोः रूपाणि वक्तव्यानि लटि स्तंभते लिटि तस्तंभे लुटि स्तंभिता लिटि स्तंभिष्यते लोटि स्तंभताम् लङि अस्तंभत विधिलिंगि स्तंभेत आशीर्लिंगि स्तंभिशिष्ट लुङि अस्तंभिष्ट लिङि अस्तंभिष्यत लिखितमस्ति स्तंभते नुम्यनुस्वारः उत्तंभते स्मारयति उदः स्था स्तंभोः पूर्वस्य इति पूर्वसवर्णसूत्रम् स्तंभते इत्यत्र उद इति उपसर्गयोगे उद स्तंभते अस्यां दशायां उदः परस्य स्तंभधातोः सकारस्य आदेः सकारस्य पूर्वसवर्णो भवति पूर्वः यः दकारः तत्सवर्णः भवति दकारसवर्णः तवर्गीयाः सर्वेपि वर्णाः त त द ध न एते सन्ति स्थानकृतम् आन्तर्यं सर्वेषां समानमेव सावरणीयं भवति स्थानस्य ऐक्ये आभ्यन्तर प्रयत्नस्य च ऐक्ये स्थानं तु रे तु ल स एतेषां वर्णानां सर्वेषां समानम् अस्ति एकम् अस्ति आभ्यन्तर प्रयत्नश्च दकारस्य स्पृष्टं प्रयत्नं स्पर्शानां स्पृष्टः सस्पृष्ट प्रयत्नः सर्वेषां तवर्ग वर्णानां वर्तते न लकारस्य न लृकारस्य नापि सकारस्य अतः एतेषां तवर्गीयाणां पञ्चानाम् अपि वर्णानां परस्परं किं वर्तते सावरणीयं सावरणीयात् पञ्चापि प्राप्ताः तत्र एतेषु प्राप्तेषु पञ्चसु सकारस्य स्थाने कः स्यात् तत्र आन्तरतम्य परीक्षा विधेया आन्तरतम्यं केन ग्राह्यं स्थानेन तु सर्वे अन्तरतमा एव सर्वेषां तवर्गाणाम् एकः एव स्थानविशेषः कः दन्तः दन्ताः ऋतुलसानां दन्ताः तर्हि अर्थकृतम् अपि आन्तर्यं भवितुं नार्हति किञ्च मात्राकृतम् अपि आन्तर्यम् अपि भवितुं नार्हति तत् किम् आन्तर्यं ग्राह्यं प्रयत्नकृतः तत्रापि बाह्यप्रयत्नकृतम् आन्तर्यं ग्राह्यम् आभ्यन्तरकृतम् आन्तर्यं ग्रहीतुं न शक्यते यतोहि तेन न भवति निवृत्तिः सवर्गाणां ये सवर्णाः सन्ति तेषां सकारेण सह आभ्यन्तरं न घटते कुतः सकारस्य आभ्यन्तरप्रयत्नः कः ईषद् विवृतम् ऊष्मणां स्वराणां च सकारः ऊष्मवर्णः वर्तते शशसः ऊष्माणः अतः ईषद् विवृतप्रयत्नः ये दकार सवर्णाः सन्ति सवर्गीयाः तेषां स्पृष्टं प्रयतनम् अतः बाह्य प्रयत्नकृत आन्तरतम्य परीक्षा ग्राह्या सकारस्य बाह्य प्रयत्नाः सन्ति विवारः श्वासः अघोषः महाप्राणश्च ते सर्वे प्रयत्नाः तवर्गेषु कस्य अस्ति हकारस्य
तकारः यद्यपि विवारः श्वासः अघोषः अस्ति किन्तु महाप्राणो नास्ति। अन्ये दकार धकार नकाराः विवार श्वासा घोषाः न सन्ति। विवार श्वासा घोषाः न सन्ति अपि तु संभार संभारणात् घोषाः सन्ति। अतः विवारस्य अघोषस्य नादस्य विवार श्वासस्य नादस्य नहीं श्वासस्य विवार श्वासा घोष प्रयत्नवतः महाप्राण प्रयत्नवतः सकारस्य स्थाने तादृशः एव वर्गद्वितीयः ठकारः। मूलेपि उक्तम् उदहस्थः स्तम्भो पूर्वस्य इति सूत्रे विवृतस्य घोषस्य सस्य तादृशः एव ठः। सकारस्य ठकारादेशो भवति। उद ठ स्तम्भते जरो झरि सवर्णे इत्यनेन हलः परस्य झरो लुपो भवति। सवर्णे झरि परे हल वर्तते दकारः तस्मात् परः झर ठकारः तस्मात् परः तत्सवर्णः झर तकारः। तर्हि तकारे परे स्तम्भते इति यः तकारः तस्मिन् झरि सवर्णे परे ठकारस्य लोपो भवति विकल्पेन। दकारस्य चर्त्वे खरिच इति रूपं जायते उत्तम्भते। इदं रूपं ठकार लोप पक्षे। ठकार लोपो भवति विकल्पेन। यदि ठकार लोपो न भवति तदा किं रूपं भवति? तदा उद थ तम्भते इत्यत्र तम्भते इति तकारे परे ठकारस्य खरिच इति चर्त्वेन तकारः स्यात् इति वक्तुं प्रयत्नः कर्तुं शक्यते। परन्तु सिद्धांत कौमुदीकारस्य मतम् अस्ति नहीं। खरिच इति चर्त्वं न भवति यतो हि त्रिपाद्यां खरिच इति पूर्वं वर्तते। उदहस्थः स्तम्भोः पूर्वस्य इति सूत्रं परं वर्तते। खरिच इति चर्त्वदृष्टौ पूर्वसवर्णस्य असिद्धतया ठकार एव नास्ति। अतः तस्य कथं भवेत्? चर्त्वं चर्त्वेन तकारो न भवति अपितु ठकार एव श्रूयते। उत्तम्भते इति रूपम्। सिद्धांत कौमुदीकार मते ठकार लोपाभाव पक्षे ठकार एव श्रूयते तस्य चर्त्वं न भवति। कुतो न भवति? उदहस्थः स्तम्भो पूर्वस्य इति पूर्वसवर्णस्य असिद्धतया। पूर्वत्र असिद्धं त्रिपाद्याम् अपि पूर्वं प्रति परं शास्त्रम् असिद्धं भवति। पूर्वं शास्त्रं किं? खरिच। परं शास्त्रं किम्? उदहस्थः स्तम्भोः पूर्वस्य तस्य असिद्धतया ठकारस्य दर्शनाभावात् चर्त्वं भवितुं नार्हति इति मतम् अस्ति सिद्धांत कौमुदीकारस्य। परन्तु अत्र नागेशादयः आचार्याः भाष्यसम्मतं सूत्रपाठक्रमम् आदाय खरिच इत्यस्यैव परत्वं स्वीकृत्य उदहस्थः स्तम्भो पूर्वस्य इत्यस्य पूर्वत्वं स्वीकृत्य चर्त्वं विदधति। चर्त्वं विधाय उत्तम्भते इति तकारत्रय विशिष्टं रूपं साधु मन्यन्ते। उत्तम्भते तकारत्रयम् अस्ति। लोपपक्षे तु तकारद्वयं भवति उत्तम्भते। ठकार लोपाभाव पक्षे ठकारस्यापि चर्त्वे उत्तम्भते एवं उत्तम्भते इति तकारत्रय विशिष्टं रूपम् इति शेखरकारादीनां मतमस्ति। भवति उत्तम्भते। उदहस्थः स्तम्भो इति पूर्वसवर्णः स्वयमेव स्मारितं ग्रन्थकारेण। उत्तम्भते अत्र धातोः सकारस्य पूर्वसवर्णः भवति। विस्तम्भते
इदम् उदाहरणं किमर्थं दत्तमस्ति? अत्र स्तन्भेः इति सूत्रेण सकारस्य षत्वं मूर्धन्यादेशो न भवति। स्तन्भेः इति सूत्रमस्ति, तेन सूत्रेण किं क्रियते? स्तन्भेः सकारस्य उपसर्गस्थात् निमित्तात् परत्वे सति षत्वं विधीयते। तत् सत्वम् अत्र कुतो न भवति? बि इति उपसर्गः, तत् स्थं निमित्तं वर्तते येन इकारः, तस्मात् परः स्तंभ धातुः अस्ति, अतः अस्य सकारस्य षत्वं स्यात्, परन्तु न भवति। कुतो न भवति? यतोहि स्तन्भेः इति सूत्रे स्तंभ धातुः नकारोपधः उपदिष्टः अस्ति, उच्चारितः अस्ति। तेन ज्ञायते यत् तत्र सूत्रे यः शौत्रः नकारोपधः धातुः स्तन्भु स्कुइभ्यः शुनुश्च इति सूत्रे उच्चारितः स एव गृह्यते, तस्यैव भवति षत्वं, न तु अयं धातुः यः अस्ति ष्टभि प्रतिबन्धे, अयं तु इदित् अस्ति। इदित्वात् नुमागमे नकारस्य अनुस्वारे परसवर्णे स्तंभ इति रूपं जायते। अयं मोपधः अस्ति, मोपधस्य तत्र ग्रहणं नास्ति, अतएव विस्तम्भते इत्यत्र षत्वं न भवति। उदः स्था स्तम्भोः पूर्वस्य इत्यत्र तु द्वयोरपि ग्रहणं भवति, यतोहि तत्र स्तम्भ इति उच्चारणं वर्तते, मोपध पाठः अस्ति, तस्मात् तत्र अस्य धातोः ग्रहणम् अस्ति, तस्यापि अस्ति। उदस्ता स्तंभो इति पूर्वसवर्णः विस्तम्भते, स्तंभेः इति षत्वं तु न भवति। स्वयमेव आशंक्य समाहितं विस्तम्भते इति प्रयोगे स्तंभेः इति सूत्रेण वि इति उपसर्गात् परस्य स्तंभ धातोः सकारस्य मूर्धन्यादेशो न भवति। कस्मान्न भवति? तस्नु विधौ निर्दिष्टस्य सौत्रस्यैव तत्र ग्रहणात्। तत्र स्तंभेः इति सूत्रे नकारोपद पाठ सामर्थ्यात् यः धातुः सौत्रः वर्तते श्नु विधौ निर्दिष्टः स्तन्भु स्तुन्भु स्तन्भु स्कुन्भु स्कुइभ्यः शुनुश्च इति सूत्रे तस्यैव ग्रहणं वर्तते। तद् बीजं तु तत्र प्रमाणं किं? तप्रमाणम् उच्यते उदः स्था स्तम्भो इति पवर्गीयोपद पाठः, स्तन्भेः इति तवर्गीयोपद पाठश्च। उदः स्था स्तम्भो पूर्वस्य इत्यत्र मकारोपद पाठः कृतः, स्तन्भेः इति सूत्रे नकारोपद पाठः कृतः। अयं पाठभेदः ज्ञापयति यत् यत्र आचार्यः उभयोः सौत्रस्यापि धातुपाठ पठितस्यापि ग्रहणम् इच्छति तत्र मकारोपदं पठति, यत्र सौत्रस्यैव ग्रहणं वाञ्छति तत्र नकारोपदं पठति। स्तन्भेः इत्यत्र नकारोपद पाठेन सौत्रस्यैव ग्रहणं न तु अस्य धातुपाठ पठितस्य इति व्याख्यानं माधवाचार्याणाम् अस्ति। तद् व्याख्यानं ग्रन्थकारेणापि स्वीकृतम् अस्ति। केचित् अस्य टकारः औपदेशिकः इत्याहुः। केचित् आचार्याः वदन्ति यत् ष्टभि धातोः यः टकारः सः ष्टुत्वकृतो न अपितु औपदेशिकः, उपदेशे एव वर्तते टकारः। अतः तेषां मते किं रूपं भवति? उच्यते तन्मते लटि ष्टम्भते। तेषां ष्टम्भ धातुः अस्ति, लटि रूपं भवति ष्टम्भते न तु स्तम्भते। एवमेव लिटि टष्टम्भे उपदेशे टकारः वर्तते, तत्कृतः मूर्धन्यः शकारः वर्तते, अतः मूर्धन्यः शकारः शकारः एव तिष्ठति, टकारः टकारः एव तिष्ठति, न मूर्धन्यस्य दन्त्यादेशो भवति न टकारस्य निवृत्तिर्भवति। अतः यथा लटि ष्टम्भते तथा लिटि टष्टम्भे, लुटि ष्टम्भिता लिटि ष्टम्भिष्यते, लोटि ष्टम्भतां लङि अष्टम्भत, विधिलिङि ष्टम्भेत, आशीर्लिङि ष्टम्भिशिष्ट,
लुङि औष्टम भिष्ट लृङि औष्टम भिष्यत एवं विधानि रूपाणि भवन्ति इत्याहुः स्तम्भते स्तम्भते अत्रैव पाठः विरम्यताम् ओम शांति शांति शांति।